नमो नमः नमः सर्वेभ्यः मित्राणि भवतां सर्वेषां हार्दं स्वागतम्। अधुना वयम् अभिज्ञानशाकुन्तलस्य प्रमुखान् अंशान् पश्यामः। इतः पूर्वं 30 अंशाः दृष्टाः। अधुना वयम् अग्रे पश्यामः 31तः अग्रे। यतोहि प्रमुखाः अंशाः यदा यदा पठ्यन्ते तदानीमेव अहं तान् सङ्कल्य अत्र स्थापयामि। अतः अहं चिन्तयामि इमे अंशाः भवतां परीक्षायाः सिद्धतायै उपकाराय कल्पेरन्। अस्तु मित्राणि, चलतु आरभामहे। तर्हि प्रथमः तावत् 31तमः अंशः अस्ति शापविमुक्तये दुर्वासा ऋषिं निवेदयत्। पश्यतु, शापविमुक्तिनिमित्तं यदा दुर्वासा ऋषिः अयम् अहं भोः इति आगत्य कथयति, तदानीं विचिन्तयन्ति यमनन्यमानसा इति तपोधनं मां न वेत्सि इति कथयति दुर्वासा ऋषि। तदनन्तरं सः प्रमत्तः कथाम् इव विस्मरिष्यति त्वाम् इति। तर्हि शापः प्रदत्तः, परन्तु शापस्य विमुक्तिनिमित्तं दुर्वासा ऋषिं का सखी निवेदयति। न्यवेदयत् नाम निवेदितवती, निवेदनं कृतवती। तर्हि का सा? प्रियंवदा। यतोहि अनसूया प्रियंवदा सखीद्वयं शकुन्तलायाः आसीत्। तर्हि प्रियंवदा एव दुर्वासा ऋषिं निवेदितवती। मेनका कस्मिन् अंके दृश्यते? पश्यतु, प्रमुखः प्रश्नः अस्ति, पात्राणि कुत्र कुत्र दृश्यन्ते। यथा मेनका अस्ति, तर्हि मेनका का? मेनका तु शकुन्तलायाः माता अस्ति। तर्हि मेनका कस्मिन् अंके दृश्यते? नाटकस्य कस्मिन् अंके मेनकायाः दर्शनं भवति? रङ्गमञ्चं प्रति आगच्छति कदा? तर्हि मेनका पञ्चमाङ्के दृश्यते। पञ्चमाङ्के यदा शकुन्तलां नीत्वा सा दूरं गच्छति, तर्हि तस्मिन् समये मेनकायाः दर्शनं भवति। तदनु गच्छ शिवास्ते पन्थानः सन्तु। कस्य इयम् उक्तिः? चतुर्थाङ्कस्य उक्तिः अस्ति, शिवास्ते सन्तु पन्थानः इति। प्रमुखाशुक्तिः बहुभिः प्रयुज्यते। तर्हि इयम् उक्तिः कस्य? कण्वस्य, काश्यपस्य कण्वस्य वर्तते। नाम शकुन्तला यदा स्वसुरालयं गच्छति, शुश्रूषस्व गुरून् कुरु प्रियसखी इति उक्त्वा अनन्तरं शिवास्ते सन्तु पन्थानः इति कथ्यते। गच्छ। गौतमी का? वृद्धा तपस्विनी अस्ति। वस्तुतः कुत्रचित् कण्वस्य भगिनी अपि उच्यते गौतमी। पुनः गौतमी वृद्धा तापसी वर्तते। तस्य आश्रमे, कण्वस्य आश्रमे गौतमी आसीत्। शकुन्तला मातृवत् आचरति स्म। यदा शकुन्तला स्वसुरालयं गच्छति, शकुन्तलया सह सार्ङ्गरवः सारद्वतः इति शिष्यद्वयं गच्छति। पुनः तपस्विनी एषा गौतमी अपि गच्छति। तदनन्तरं परिजनाः के? दाक्षिण्यं भव परिजने इति अस्ति। तर्हि परिजनः कः? परिजनः नाम सेवकः जनः, भृत्याः भवन्ति खलु। भाग्येषु अनुत्सेकिनी इति कथ्यते। नाम यदा भाग्यशीला भवति तस्मिन् समये अपि परिजनेषु, सेवकजनेषु त्वं दाक्षिण्यं प्रदर्शय इति कण्वः उपदिशति। अभिज्ञानशाकुन्तलस्य सुप्रसिद्धः टीकाकारः। टीकाकारविषये प्रश्नः आगच्छति। राघवभट्टः वर्तते। तर्हि अभिज्ञानशाकुन्तलस्य टीकाकारः राघवभट्टः अस्ति, सुप्रसिद्धः। टीकाविषये एकं भिन्न वीडियो भविष्यति, यत्र केवलं टीकाकाराणां सङ्कलनं भविष्यति। तदनन्तरम् अभिज्ञानशाकुन्तलस्य जर्मन् भाषायाः अनुवादकः कः? अभिज्ञानशाकुन्तलस्य जर्मन् भाषायाः वस्तुतः एतत् विकल्पात्मकप्रश्नेषु अपि आसीत्। तर्हि अभिज्ञानशाकुन्तलस्य जर्मन् भाषायाः कः अस्ति अनुवादकः? जर्ज् फास्टर्। जर्ज् फास्टर् महोदयः 1791 इति तमे वर्षे एतस्य अभिज्ञानशाकुन्तलस्य अनुवादं कृतवान् जर्मन् भाषया। पश्यतु, जर्मन् जर्ज्, अत्रापि जर्ज् अत्रापि ज इति अस्ति, अतः अशुद्धं न भविष्यति। जर्ज् फास्टर् जर्मन् भाषया, जर् इति अस्ति। मेनकायाः सखी का? मेनका तु आसीत् अप्सरा, परन्तु मेनकायाः सखी का आसीत्? सानुमति। अभिज्ञानशाकुन्तले कस्य छन्दसः सर्वाधिकप्रयोगः भवति? पश्यतु, तत्र बहवः नाम बहूनि छन्दांसि प्रयुक्तानि, परन्तु कस्य छन्दसः सर्वाधिकप्रयोगः? आर्याछन्दसः एव अधिकः प्रयोगः अस्ति। तत्र
196 नाम श्लोकः वर्तन्ते, परन्तु तेषु श्लोकेषु 39 श्लोकेषु एतस्य छन्दसः प्रयोगः वर्तते। शकुन्तलायाः जन्मवृत्तान्तं राजानं सूचयति। शकुन्तलायाः जन्मवृत्तान्तं नाम कदा जन्म प्राप्तवती तस्मिन् तद्विषयं राजानं सूचयति। का अनसूया सूचयति। अनसूया शकुन्तलायाः जन्मवृत्तान्तं सूचयति। नाम यदा राजा दुष्यन्तः आगतवान् तस्मिन् समये सः वदति एषः प्राय नाम भिन्न गोत्रे भवति अथवा असवर्णा प्रसूता भवेत्, परन्तु तस्याः जन्मवृत्तान्तं न ज्ञातमासीत् दुष्यन्तेन। तर्हि शकुन्तलायाः जन्मवृत्तान्तं राज्ञः समीपे नाम दुष्यन्तस्य कृते सूचयति अनसूया सखी। करभकः नामकः दूतः द्वितीयाङ्के दुष्यन्तमातुः सन्देशम् आनयति। वस्तुतः दुष्यन्तस्य माता या आसीत् तस्याः व्रतम् आसीत्। व्रतसमये दुष्यन्तः तत्र भवेत् इति मातुः चिन्तनम् आसीत्। तत् नाम तं सन्देशं नीत्वा यः दूतः आगतः आसीत् नाम दुष्यन्तस्य समीपे, भो राजन् मातुः समीपे गन्तव्यमिति सूचनां प्रदातुं। तर्हि तस्य दूतस्य नाम कः? नाम किं? करभकः वर्तते। शाकुन्तले 24 छन्दसां प्रयोगः भवति। कदाचित् प्रश्नः भवति शाकुन्तले कति छन्दसां प्रयोगः, कतीनां छन्दसां प्रयोगः भवति? तर्हि 24 छन्दसां प्रयोगः भवति। शर्मिष्ठायाः सपत्नी का? सपत्नी नाम किं? नाम पत्युः अपि इतोपि एका पत्नी भवति चेत् सपत्नी कथ्यते। तर्हि शर्मिष्ठा ययाति उभयोः पुत्रः पुरुः इति कथ्यते। तर्हि शर्मिष्ठायाः एका सपत्नी नाम तत्र ययातेः अपि एका पत्नी आसीत् अन्या, तस्याः नाम देवयानी वर्तते। तदनन्तरं कस्मिन् अङ्के स्त्रीपात्रं नास्ति? मोस्ट् इम्पोर्टेण्ट् क्वश्चिन्। अभिज्ञानशाकुन्तलस्य कस्मिन् अङ्के स्त्रीपात्रं न वर्तते? द्वितीय अङ्के। पश्यतु, द्वितीय अङ्के तत्र स्त्रीपात्रं नास्ति। यतोहि विदूषकः अस्ति, सेनापतिः अस्ति, सूतः वर्तते, पुनः सैनिकाः आगच्छन्ति, करभकः अस्ति। नाम तत्र विदूषकस्य एव प्राधान्यं वर्तते। विदूषकः तत्र द्वितीय अङ्के दृश्यते आरम्भतया। तर्हि तत्र नाम सर्वेपि पात्रविशेषाः एव वर्तन्ते, परन्तु स्त्रीपात्रं न दृश्यते द्वितीय अङ्के। विदूषकस्य प्रथमदर्शनं कस्मिन् अङ्के? पश्यतु, अहम् इदानीमेव उक्तवान्, विदूषकः यः अस्ति माढव्यः तस्य प्रथमदर्शनं कस्मिन् अङ्के भवति? नाम दर्शकाः कस्मिन् अङ्के विदूषकं पश्यन्ति? द्वितीय अङ्के एव भवति। अत्र विदूषकः नाम कमेडियन्। वस्तुतः तस्य मित्रं नाम दुष्यन्तस्य मित्रं वर्तते। सः तस्य वाक्चातुर्येण अपि हासयति दर्शकान्। ययातेः प्रियपत्नी का? शर्मिष्ठा। ययातेः देवयानी अपि पत्नी आसीत्, शर्मिष्ठा अपि आसीत्, परन्तु ययातेः प्रियपत्नी शर्मिष्ठा वर्तते। तदनन्तरं दुष्यन्तस्य पूर्वजः कः? दुष्यन्तस्य पूर्वजः पुरुवंशी। वस्तुतः पुरुवंशजः पौरवाः इति बहुत्र दृश्यते। मूनीनां धनं किमस्ति? संयमः, संयमधनं। तर्हि संयमधनाः, संयमः एव धनं यस्य सः संयमधनं। मुनीनां धनम् अस्ति संयमः। तपः अपि वर्तते, तपोधनं माम् इति कथ्यते। प्रकृतिपेलवा का? शकुन्तला। नाम प्रकृत्या पेलवा नाम कोमला, सरला, नाम कोमलाङ्गी। तर्हि प्रकृतिपेलवा शकुन्तला अस्ति। वस्तुतः प्रकृतिपेलवा इति पदं कदा गच्छति? यदा अनसूया पुनः प्रियंवद उभयोः जानीतः यत् इदानीं दुर्वासः शापं दत्तवान्, तस्मिन् समये शकुन्तलायाः कृते न वक्तव्यं शापविषये। तस्मिन् समये सा वदति प्रकृतिपेलवा शकुन्तला इति। कस्मिन् समये शकुन्तलायाः उत्सवः भवति? आद्येव कुसुमाप्रसूतिसमये यस्य भवति उत्सवः। श्लोकचतुष्टयेषु द्वितीयः श्लोकः वर्तते, पातुं न प्रथमं व्यवस्यति जलम् इत्यत्र। तर्हि आद्ये नाम कुसुमप्रसूतिसमये एव शकुन्तलायाः उत्सवः भवति। सूर्योदये का शिखामज्जिता? शिखामज्जिता का? सूर्योदयसमये नाम तत्र शकुन्तला एव अस्ति शिखामज्जिता। सर्वाधिक श्लोकाः कस्मिन् अङ्के वर्तन्ते? मोस्ट् इम्पोर्टेण्ट् क्वश्चिन्। नाम 7 अङ्केषु कस्मिन् अङ्के अधिकाः श्लोकाः वर्तन्ते? तर्हि 7 अङ्के एव अधिकाः श्लोकाः सन्ति। सर्वाधिकश्लोकसङ्ख्या कस्मिन् अङ्के? 7 अङ्के वर्तते। दुष्यन्तस्य मित्रं वर्तते माढव्यः, सः एव विदूषकः अस्ति, तस्य प्रथमं दर्शनं द्वितीय अङ्के भवति।
तदनु अभिज्ञानशाकुन्तले करभकः कः इति राज्ञः सेवकः वर्तते, दूतः अपि कथितः अत्र। दूतत्वेन सह आगतः अस्ति करभकः, सः मातुः सन्देशं नीत्वा आगतवान्। वैतालिकः कः, नामविषये यदा प्रश्नः गच्छति तदानीं सन्देहः भवति। वस्तुतः वैतालिक इति अमरकोशं वयं पश्यामः, स्तुतिं यः करोति तस्य नाम वैतालिकः भवति। तर्हि स्तुतिपाठकः अस्ति वैतालिकः। द्वितीया तापसी किम् आशीर्वदति, पश्यतु अत्र प्रथमा द्वितीया तृतीया इति तपस्विनी त्रयं। तर्हि प्रथमा किं कथयति, प्रथमा वदति नाम तत्र महाराज्ञी पदम् अलङ्करोतु इति, तत् वरत्वेन नाम आशीर्वादः दीयते। द्वितीया किं वदति, वीरप्रसविनी भव। तृतीया वदति भर्तुः बहुमता भव इति। तत्र तपस्विनां विषये तत्र चतुर्थाङ्के भवन्तः किञ्चित् पश्यन्तु, चतुर्थाङ्के आगच्छति यदा शकुन्तला गच्छति तस्मिन् समये ताः आशीर्वदन्ति। तर्हि द्वितीया तापसी वदति वीरप्रसविनी भव, वत्से वीरप्रसविनी भव। तृतीया वदति भर्तुः बहुमता भव। प्रथमा तपस्वी किं वदति, प्रथमा वदति नाम वस्तुतः महाराणीपदम् अलङ्करोति इति। नाम भर्तुः यः शब्दः अस्ति नाम प्रसिद्धः शब्दः महाराणी इति कृते तत् पदं भवति प्राप्नोति इति। तदनन्तरं दुष्यन्तः शकुन्तलाई अङ्गुलीयकं कस्मिन् अङ्के ददाति, प्रसिद्धः प्रश्नः अस्ति, बहुवारं नेट् परीक्षायामपि आगतं। कस्मिन् अङ्के तत्र मुद्रिका दीयते यदि वयं पश्यामः तर्हि मुद्रिका कस्मिन् अङ्के दीयते, तृतीय अङ्के एव मुद्रिका दीयते। शकुन्तला कस्याः आग्रहेण प्रेमपत्रम् अलिखत्, कस्याः आग्रहेण, प्रियंवदायाः आग्रहेण। दुष्यन्तस्य सेनापतिः कः, भद्रसेनः। भद्रसेनः पश्यतु द्वितीय अङ्के आगच्छति भद्रसेनः। तत्र सः वदति यत् तत्र मृगया कारणेन कृशत्वम् आगच्छति शरीरे, वेदस्य हानिः भवति, तत्सर्वं तस्मिन् समये माढभ्यः निन्दति, अरे गच्छ इति। तदनन्तरं दुष्यन्तस्य मन्त्री कः, एतदपि प्रश्नः भवति। सेनापतिः वर्तते भद्रसेन, सेन इत्यत्र पश्यतु सेनापति, सेन उभयत्र, तर्हि तदपि ट्रिक् भवति। मन्त्री कः, पिशूनः। पश्यतु पिशूनवाक्यं यद् भवति नाम एकस्य कथां नीत्वा अन्यस्मिन् समये वक्तव्यम्, अन्यस्य कथाम् अन्यस्य कृते वक्तव्यम्, एतत् गूढं न स्थापयन्ति, पिशूनवाक्यं यद् भवति। परन्तु मन्त्री अस्ति पिशूनः, एतत् किञ्चित् भवति स्मरणे स्थापनीयम्। इन्द्रस्य अस्त्रं किमस्ति, इन्द्रस्य अस्त्रं वज्रं वर्तते, इन्द्रस्य पत्नी शचिः वर्तते, इन्द्रस्य सारथी मातलिः वर्तते। अभिज्ञानशाकुन्तले इमे प्रश्नः दृष्टः, अतः मया लिखितं, यदि आवश्यकं भवद्भिः स्मरणीयं। पुनः इन्द्रस्य पुत्र वर्तते जयन्तः। इन्द्रस्य पुत्रः कः, जयन्तः। इन्द्रस्य पुत्रः जयन्तः, इन्द्र के पुत्र का नाम तत्र संस्कृते भवति, इन्द्रस्य पुत्रः जयन्तः वर्तते। अप्सरातीर्थात् शकुन्तलायाः अपहरणं का करोति, अप्सरातीर्थ यत्र वर्तते, वस्तुतः अप्सरातीर्थ नाम शचीतीर्थ एव कथ्यते। तर्हि अप्सरातीर्थात् शकुन्तलायाः अपहरणं का करोति, मेनका एव, मेनका अपहरणं करोति। अप्सरातीर्थस्य अन्यनाम वर्तते शचीतीर्थ, अप्सरातीर्थस्य अन्यनाम शचीतीर्थ वर्तते। तदनन्तरं शकुन्तलायाः उपस्थितिः कस्मिन् अङ्के न भवति। मित्राणि, एतत् किञ्चित् भवन्तः स्मरणीयं, यत् पश्यतु कुत्र कुत्र दर्शनं न भवति, शकुन्तलायाः दर्शनं कुत्र कुत्र न भवति। तर्हि द्वितीयषष्ठयोः अङ्कयोः, द्वितीय अङ्के अपि न भवति, षष्ठ अङ्केपि न भवति। दुष्यन्ताय कण्वशिष्याणाम् आगमनस्य सूचनां कः ददाति, दुष्यन्तस्य कृते, दुष्यन्ताय कण्वशिष्याः यदा आगच्छन्ति तस्मिन् समये तेषां शिष्याणाम् आगमनविषयिणीं सूचनां कः ददाति दुष्यन्तस्य कृते, कञ्चुकी एव सूचयति। शान्तिजलं का आनयति, गौतमी शान्तिजलम् आनयति, नाम श्वशुरालये गमनसमये शान्तिजलं नीत्वा आगच्छति। वस्तुतः इमे प्रमुखाः अंशाः आसन्, अन्येपि अंशाः इदानीं टङ्किताः सन्ति, तत्र अहं परिशील्य पुनः श्वः अत्र स्थापयामि। वस्तुतः तत्र टङ्कणे कुत्रचित् त्रुटिः भवति, कुत्रचित् अत्र इदानीं पश्यतु, एतत् हिन्दी मध्ये एव अभवत्, तस्य परिशीलनं न जातम्, अतः तत्र किञ्चित्
भवतां सहयोगम् इच्छामि। यत्र कुत्रचित् अपि अशुद्धिः अस्ति भवन्तः सूचयन्तु। यदि दोषाः वर्तन्ते अहम् अवश्यं तान् दोषान् परिष्कृत्य डिस्क्रिप्षन् मध्ये लेखिष्यामि। मित्राणि, वयम् इतोपि अवशिष्टान् अंशान् प्रायः तत्र पुस्तिकायां लिखिताः सन्ति, प्रायः 110 तान् अंशान् वयं सम्पूर्णं कुर्मः। इतोपि 71 तः 110 पर्यन्तं श्वः वयम् आलोचयामः। अस्तु मित्राणि, वयं पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः। यदि भवन्तः इच्छन्ति एतत् अन्येषां कृते अपि प्रेषयितुम् अर्हन्ति, यदि तेषां कृते उपकाराय कल्पते। अस्तु, पुनर्मिलामः।